संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने संबोधन रूपों का अभ्यास किया। इस पाठ में एक बार फिर से सभी विभक्तियों के रूपों का एक साथ अभ्यास करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतीनां हार्दं स्वागतम्। वयं पूर्वतन पाठे सप्तानामपि विभक्तीनां रूपाणि ज्ञातवन्तः। इदानीं किञ्चिदिव पुनस्मरणं कुर्मः। गोविन्दः इति अकारान्त शब्दः। तस्य एकवचने सप्तसु विभक्तिषु कथं रूपाणि भवन्ति, वाक्यानि कथं भवन्ति इति इदानीं दर्शयामि। गोविन्दः विद्यालयं गच्छति। गोविन्दम् अहं पश्यामि। गोविंदेन सह रमेशः अपि गच्छति। गोविंदाय बालकः धनं ददाति। गोविंदात् फलं स्वीकरोति। गोविन्दस्य माता गृहे अस्ति। गोविन्दे उत्तमाः गुणाः सन्ति। हे गोविन्दा, भवान् कथमस्ति? एवं गोविन्द शब्दस्य सप्तसु विभक्तिषु अपि अहं वाक्यानि उक्तवान्। भवत्यः अपि अवश्यम् एतादृशानि वाक्यानि वक्तुं शक्नुवन्ति। पूर्वतन पाठे एकं श्लोकमपि भवत्यः श्रुतवत्यः। रामो राजमणिः सदा विजयते। तस्मिन् श्लोके सप्तसु विभक्तिषु अपि वाक्यानि आसन्। तादृशमेव सप्तविभक्तियुक्त श्लोकम् इदानीं वयं शृणुमः। कृष्णो रक्षतु मां चराचर गुरुः, कृष्णं नमस्याम्यहम्। कृष्णेनामरशत्रवो विनिहताः, कृष्णाय तस्मै नमः। कृष्णादेव समुत्थितं जगदिदं, कृष्णस्य दासोऽस्म्यहम्। कृष्णे भक्तिरचञ्चलास्तु भगवन्, हे कृष्ण तुभ्यं नमः। कृष्णो रक्षतु मां चराचर गुरुः, कृष्णं नमस्याम्यहम्। कृष्णेनामरशत्रवो विनिहताः, कृष्णाय तस्मै नमः। कृष्ण शब्दस्य सप्तविभक्ति रूपाणि कानि इति इदानीं विवृणोमि। कृष्णः, कृष्णं, कृष्णेन, कृष्णाय, कृष्णात्, कृष्णस्य, कृष्णे, हे कृष्ण, एवं सप्त रूपाणि सन्ति। एतानि रूपाणि एतस्मिन् श्लोके सन्ति वा इति एकवारम् अवलोकयामः। कृष्णो रक्षतु मां चराचर गुरुः। कृष्णो रक्षतु, कृष्णः अस्ति। का विभक्तिः? प्रथमा विभक्तिः। कृष्णं नमस्याम्यहम्, कृष्णं द्वितीया विभक्तिः। कृष्णेन अमरशत्रवो विनिहताः, कृष्णेन का विभक्तिः? तृतीया विभक्तिः। उत्तमं, कृष्णेन तृतीया विभक्तिः। कृष्णाय तस्मै नमः, कृष्णाय चतुर्थी विभक्तिः। का विभक्तिः? चतुर्थी विभक्तिः। उत्तमं। कृष्णात् एव समुत्थितं जगदिदम्। एतत् जगत् कृष्णात् एव उत्थितं। कृष्णात् का विभक्तिः? पंचमी विभक्तिः। उत्तमं, पंचमी विभक्तिः। कृष्णस्य दासः अस्मि अहम्। अहं कृष्णस्य दासः अस्मि। कृष्णस्य का विभक्तिः? षष्ठी विभक्तिः। कृष्णे भक्तिः अचंचला अस्तु भगवन्। कृष्णे भक्तिः अचंचला अस्तु। कृष्णे
का विभक्ति? सप्तमी विभक्ति। हे कृष्णा तुभ्यं नमः। हे कृष्णा तुभ्यं नमः। हे कृष्णा का विभक्ति? उत्तमं। संबोधन विभक्ति अथवा प्रथमा विभक्तेः विभागः एव संबोधन विभक्तिः। एवं एतस्मिन् श्लोके कृष्ण शब्दस्य एकवचनस्य सप्त रूपाणि अपि प्रयुक्तानि सन्ति। इस श्लोक में अकारांत पुल्लिंग कृष्ण शब्द के सातों विभक्तियों के एक वचन के रूपों का प्रयोग हुआ है। एकस्य शब्दस्य सप्तसु विभक्तिषु अपि वाक्यानि वक्तुं वयं ज्ञातवन्तः, परन्तु तादृशानि उदाहरणानि अहमेव उक्तवान्, भवत्यः न उक्तवत्यः। यदि एकैका अपि अभ्यासं करोति भाषायां प्रभुत्वम् आयाति। तदर्थम् इदानीं वयम् अभ्यासं कुर्मः। एका एव सप्तसु अपि विभक्तिषु वाक्यानि वदति। सरलं शब्दं स्वीकुर्मः। भवतीनां साहाय्यार्थम् एकं पत्रकमपि स्थापयामि। पत्रके एकस्य शब्दस्य सप्तसु अपि विभक्तिषु रूपाणि भवन्ति। तद्दृष्ट्वा तमेव शब्दं न वदन्ति, अन्यं शब्दं स्वीकृत्य तत्र भवत्यः वाक्यानां प्रयोगं कुर्वन्ति। का वदति? श्रीमन् अहं वदामि। अस्तु वदतु। रमेशः अस्ति। माता रमेशम् आह्वयति। गोविन्दः रमेशेन सह क्रीडति। रमेशाय धनं ददामि। रमेशात् पुस्तकं स्वीकरोमि। रमेशस्य गृहं जयनगरे अस्ति। रमेशे दुर्गुणः नास्ति। हे रमेश अत्र आगच्छतु। इदानीम् अन्यरीत्या सप्तविभक्तीनामपि अभ्यासं कुर्मः। एका एव सप्तविभक्तिरूपाणि न वदति। एकैकां विभक्तिम् उपयुज्य वाक्यं वदति। वदन्ति वा? बालकः क्रीडति। माता बालकं पृच्छति। पिता बालकेन सह गच्छति। उत्तमम्। बालकाय पुस्तकं ददामि। बालकात् लेखनीं स्वीकरोमि। बालकस्य वाहनम् अत्र अस्ति। उत्तमम्। बालके सद्गुणः अस्ति। हे बालक कुत्र गच्छति? बहु उत्तमम्। इदानीं भवत्यः ज्ञातवत्यः। एवमिव अन्यं शब्दं स्वीकृत्य वदन्ति वा? शिक्षकः सम्यक् पाठयति। अहं शिक्षकं नमामि। शिक्षकेन सह पठामि। शिक्षकाय नमः। शिक्षकात् पत्रं स्वीकरोमि। शिक्षकस्य गृहं कुत्र अस्ति? उत्तमम्। शिक्षके कौशलम् अस्ति। हे शिक्षक मां पाठयति वा? बहु उत्तमम्। गुरुः इति उकारान्तशब्दः। तस्य शब्दस्य सप्तसु अपि विभक्तिषु रूपाणि एकस्मिन्नेव श्लोके सन्ति। तादृशमेकं श्लोकम् इदानीं वयं शृणुमः। गुरुरेव गतिः गुरुमेव भजे गुरुनैव सहास्मि नमो गुरवे न गुरोरधिकः शिशुरस्मि गुरोः मतिरस्तु गुरौ मां पाहि गुरो गुरुरेव गतिः गुरुमेव भजे गुरुनैव सहास्मि नमो गुरवे न गुरोरधिकः शिशुरस्मि गुरोः मतिरस्तु गुरौ मां पाहि गुरो। श्लोकं श्रुतवत्यः खलु? बहु समीचीनम्। एतस्मिन् श्लोके गुरुशब्दस्य सप्तविभक्तिरूपाणि अपि सन्ति। तर्हि भवत्यः एव वदन्तु, गुरुशब्दस्य प्रथमा विभक्तिः का? गुरुः। उत्तमम्। द्वितीया विभक्तिः का? गुरु। तृतीया? गुरुणा। चतुर्थी? गुरवे। पंचमी? गुरोः। षष्ठी? गुरोः। सप्तमी? गुरौ। संबोधनम्? हे गुरो। गुरुशब्दस्य
सप्तसु अपि विभक्तिषु रूपाणि सम्यक् गृहीतवत्यः। एतस्मिन् श्लोके बहु सुन्दरतया सरलैः वाक्यैः ताः विभक्तयः दर्शिताः सन्ति। कथमिति पश्यामः। गुरुरेव गतिः, गुरुः गुरुः एव गतिः, गुरुः प्रथमा विभक्तिः। गुरुमेव भजे, गुरुम् एव भजे, गुरुं द्वितीया विभक्तिः। गुरुणा एव सह अस्मि, गुरुणा सह एव अस्मि, गुरुणा तृतीया विभक्तिः। नमो गुरवे, गुरवे चतुर्थी विभक्तिः। न गुरोः अधिकः, गुरोः अधिकः नास्त्येव, गुरोः पंचमी विभक्तिः। शिशुरस्मि गुरोः, गुरोः शिशुः अस्मि, गुरोः अत्र षष्ठी विभक्तिः। मतिः अस्तु गुरौ, गुरौ मम मतिः अस्तु, गुरौ सप्तमी विभक्तिः। गुरो मां पाहि, गुरो मां पाहि, गुरो संबोधनम्। बहु सम्यक्तया अत्र सप्त अपि विभक्तयः दर्शिताः सन्ति। ज्ञातवत्यः वा? गुरु उकारांत पुल्लिंग शब्द है। इसके सातों विभक्तियों के एक वचन के रूपों का प्रयोग इस श्लोक में हुआ है। एतावत् पर्यन्तं पुल्लिंग शब्दानां सप्तसु विभक्तिषु वाक्यानि उक्तवत्यः अथवा श्रुतवत्यः। इदानीं स्त्रीलिंगे कथं रूपाणि भवन्ति सप्तसु विभक्तिषु इति पश्यामः। राधा आकारान्त स्त्रीलिंग शब्दः। तस्य शब्दस्य रूपाणि एकत्र संग्रहीतानि सन्ति। तानि पश्यामः। राधा आकारान्त स्त्रीलिंग शब्दः। राधा, हे राधे, राधां, राधया, राधायै, राधायाः, राधायाः, राधायाम् एवं रूपाणि भवन्ति। आकारान्त स्त्रीलिंग शब्दस्य एकवचने सप्तसु विभक्तिषु रूपाणि। इदानीं वाक्यरीत्या अभ्यासं कुर्मः। आरम्भे उदाहरणम् अहं दर्शयामि। राधा गृहे अस्ति, प्रथमा विभक्तिः। हे राधे, गृहे किं करोति? राधां, राधाम् अहम् आह्वयामि। राधया सह अनुजः अस्ति। राधायै अनुजः धनं ददाति। राधायाः धनं मित्रं स्वीकरोति। राधायाः अनुजः सुन्दरः। अत्र राधायाः पंचम्यामपि रूपं भवति, षष्ठ्यामपि राधायाः इति रूपं भवति। संदर्भानुगुणं विभक्तिः अत्र गृहीतव्या। राधायाः धनं स्वीकरोति, तदा स्वीकरोति, तदर्थं तत्र पंचमी विभक्तिः इति ज्ञातव्यम्। राधायाः अनुजः सम्यक् अस्ति, तदा षष्ठी विभक्तिः इति ज्ञायते। रूपं समानं, संदर्भानुगुणं तत्र विभक्तिभेदः ज्ञातव्यः। राधायां विनम्र स्वभावः अस्ति, राधायां विनम्र स्वभावः अस्ति। एवं अहं सप्तसु अपि विभक्तिषु रूपाणि अपि उक्तवान्, वाक्यानि अपि उक्तवान्। ज्ञातः वा? समीचीनम्। इदानीम् एकैका अपि वाक्यानि वदति। एका प्रथमा विभक्तौ, द्वितीया द्वितीया विभक्तौ, तृतीया तृतीया विभक्तौ, एवं वयं वाक्यानि वदामः। लता पठति। हे लते पश्यतु। लतां पीडयामि। उत्तमम्। लतया सह सखी अस्ति। लतायै लेखनीं ददामि। लतायाः वस्त्रं स्वीकरोमि। बहु उत्तमम्। लतायाः लेखनी। लतायां शक्तिः अस्ति। बहु उत्तमम्। इदानीम् अन्यविधम् अभ्यासं कुर्मः। कृष्णः मम देवः। अहं कृष्णं नमामि। कृष्णेन सह वासम् इच्छामि। कृष्णाय नमः। कृष्णात्
वरं प्राप्नोमि कृष्णस्य पूजां करोमि कृष्णे मम अचला भक्तिः हे कृष्ण मां रक्षतु। एवं कृष्ण शब्दस्य सप्तसु विभक्तिषु वाक्यानि सन्ति। इदानीम् अहम् एकं वाक्यं पठामि। कृष्णः मम देवः, कृष्णः एव हरिः, अतः भवत्यः कृष्ण शब्दस्य स्थाने हरिः इति प्रयोगं कुर्वन्तु। ज्ञातं वा? आम्, ज्ञातम्। कृष्णः मम देवः, हरिः मम देवः, अहं कृष्णं नमामि, अहं हरिं नमामि, कृष्णेन सह वासम् इच्छामि, हरिणा सह वासम् इच्छामि, कृष्णाय नमः। हरये नमः। उत्तमं, हरये नमः। कृष्णात् वरं प्राप्नोमि, हरये वरं प्राप्नोमि, कृष्णस्य पूजां करोमि, हरेः पूजां करोमि, कृष्णे मम अचला भक्तिः। हरौ मम अचला भक्तिः, कृष्णे, परन्तु हरिशब्दस्य हरौ, पुनः वदन्तु, कृष्णे मम अचला भक्तिः। हरौ मम अचला भक्तिः, हे कृष्ण मां रक्षतु। हे हरे मां रक्षतु। कृष्ण शब्दस्य स्थाने इकारान्त हरिशब्दम् उक्तवत्यः। एवमेव इदानीम् उकारान्त विष्णुशब्दं वदन्तु। कृष्णः मम देवः, विष्णुः मम देवः, अहं कृष्णं नमामि, अहं विष्णुं नमामि, कृष्णेन सह वासम् इच्छामि, विष्णुना सह वासम् इच्छामि, विष्णुना सह वदन्तु, विष्णुना सह वासम् इच्छामि, कृष्णाय नमः, विष्णवे नमः, कृष्णात् वरं प्राप्नोमि, विष्णोः वरं प्राप्नोमि, विष्णोः वरं प्राप्नोमि, कृष्णात् वरं प्राप्नोमि, विष्णोः वरं प्राप्नोमि, कृष्णस्य पूजां करोमि, विष्णोः पूजां करोमि, कृष्णे मम अचला भक्तिः। विष्णवे मम अचला भक्तिः, कृष्णे विष्णौ, कृष्णे मम अचला भक्तिः। विष्णौ मम अचला भक्तिः, हे कृष्ण मां रक्षतु। हे विष्णु मां रक्षतु। इदानीं वयम् एकं सुभाषितं शृणुमः। न कश्चित् कस्यचिन्मित्रम्, न कश्चित् कस्यचिद्रिपुः, न कश्चित् कस्यचिन्मित्रम्, न कश्चित् कस्यचिद्रिपुः, व्यवहारेण जायन्ते मित्राणि रिपवस्तथा, व्यवहारेण जायन्ते मित्राणि रिपवस्तथा, न कश्चित् कस्यचिन्मित्रम्, न कश्चित् कस्यचिद्रिपुः, व्यवहारेण जायन्ते मित्राणि रिपवस्तथा, व्यवहारेण जायन्ते मित्राणि रिपवस्तथा। श्रुते सुभाषिते मित्रत्वमपि शत्रुत्वमपि सहजतया न भवति, अस्माकं व्यवहारकारणतः भवति इति वर्णितमस्ति। उदाहरणार्थं गुहः रामस्य मित्रमभवत्। कारणं किं? गुहः रामस्य साह्यं कृतवान्। रावणः रामस्य शत्रुः जातः। कारणं किं?
रामस्य अन्याय्यं रावणः आचरितवान्। व्यवहारकारणतः शत्रुत्वं मित्रत्वं च भवति। सहजतया एकः एकस्य मित्रं वा शत्रुः वा न भवति। एवम् उत्तमव्यवहारः भवति चेत् मित्रत्वस्य सम्पादनं भवति। अस्माकं व्यवहारः एव मित्रस्य सम्पादने कारणं भवति। एवमेव यदि वयम् अन्याय्यम् आचरामः कश्चन शत्रुः जायते। अतः श्लोके वदति न कश्चित् कस्यचित् मित्रं न कश्चित् कस्यचित् शत्रुः। व्यवहारतः एव शत्रुः जायते मित्रं जायते इति वर्णितमस्ति। सुभाषित का अर्थ। स्वभावतः कोई किसी का न तो मित्र होता है और न ही शत्रु। वस्तुतः मित्र और शत्रु तो व्यक्ति के व्यवहार से ही बनते हैं। इदानीम् एकां कथां वदामि, सावधानेन शृण्वन्तु। किञ्चन गुरुकुलं। गुरुः कृष्णाजिने उपविश्य अध्ययनं कुर्वन् अस्ति। तस्य पार्श्वे प्रियः शिष्यः उपविश्य स्वाध्यायं कुर्वन् अस्ति। तस्मिन् समये एकः राजदूतः आगतवान्। सः आस्थानपण्डितस्य राजदूतः। सः एकं पत्रं गुरवे दत्तवान्। गुरुः पठितुम् आरब्धवान्। यथा यथा पठितवान् तथा तथा गुरोः मुखं म्लानं जातम्। तदा शिष्यः गुरुं पृष्टवान्, गुरो, पत्रे कः विषयः अस्ति, कस्य पत्रम् इति पृष्टवान्। तदा गुरुः उक्तवान्, आस्थानपण्डितस्य पत्रं, कोऽपि विशेषः नास्ति। पुनः शिष्यः पृष्टवान्, यदि पत्रे कोऽपि विशेषः न अभविष्यत्, भवतः मुखं म्लानं न अभविष्यत्, कश्चन विशेषः अस्त्येव इत्युक्तवान्। गुरोः मौनमेव उत्तरम् आसीत्। शिष्यः तत् पत्रं स्वीकृत्य पठितवान्। तस्य कोपः आगतः। कम्पमानस्वरेण सः उक्तवान्, वयं किमपि न दद्मः, मम गुरुः मानधनः अस्ति, कस्यचित् कृपया अस्माकं गुरुकुलं न चलति इति सूचितवान्। पूर्वतनकाले आस्थानपण्डितस्य महत् बलं भवति स्म। तस्य आज्ञा आवश्यकी आसीत् गुरुकुलचालनार्थम्। अन्यच्च राज आस्थानपण्डितः एव पदवीं ददाति स्म शिष्येभ्यः। शास्त्री, विद्वान्, आचार्यः इत्यादि पदवीः आस्थानपण्डित एव ददाति स्म। तदर्थम् आस्थानपण्डितं भीत्या गौरवेण सर्वे आचार्याः पश्यन्ति स्म। अन्यच्च एषः राजपण्डितः धनाशाग्रस्तः आसीत्, गर्वितश्च आसीत्। सर्वैः गुरुकुलचालकैः धनं दातव्यमिति आज्ञां दत्तवान् आसीत्। अस्माकं कथायाः नायकः गुरुः दरिद्रः आसीत्। तस्य समीपे राजास्थानपण्डिताय धनं दातुं नासीदेव धनम्। अतः सः खिन्नः आसीत् पत्रं पठित्वा। पत्रे लिखितमासीत्, यदि शुल्कं न दीयते दण्डनं दीयते इति। अतः एव शिष्यः तत् पठित्वा कोपेन उक्तवान्, शुल्कं न दीयते इति। राजदूतः प्रतिगत्य राजास्थानपण्डितं प्रवृत्तं सर्वं निवेदितवान्। आस्थानपण्डितः कुपितः जातः। कश्चन सामान्यः शिष्यः एतादृशवाक्यानि उक्तवान् वा? तस्य नामादिकं विचार्य आगच्छन्तु इति राजदूतान् आस्थानपण्डितः गुरोः समीपं प्रेषितवान्। राजदूताः आगत्य शिष्यस्य नाम ज्ञातवन्तः। भवान् कस्मिन् शास्त्रे निपुणः, अथवा भवान् कविः वा इति राजदूताः तं विचारितवन्तः। तदा शिष्यः एवम् उत्तरं दत्तवान्, अहं न केवलं कविः, न केवलं शास्त्रज्ञः, अपितु राजास्थानपण्डितस्य गर्वं भञ्जयितुमपि समर्थः इति राजदूतम् उक्तवान्। राजदूतः
प्रतिगत्य राजास्थानपण्डितं पुनः प्रवृत्तं सर्वं निवेदितवान्। इदानीम् आस्थानपण्डितस्यापि कोपः आगतः। यदि शिष्यस्य शास्त्रज्ञानमस्ति तर्हि शास्त्रचर्चा भवतु अस्माकम् आस्थाने, तं चर्चायां पराजयिष्यामि इति गर्जितवान्। तथैव वाददिनमपि निश्चितम्। अस्माकं प्रियशिष्यः आस्थानं गर्जन्नेव प्रविष्टवान्। अहं मीमांसाशास्त्रे पण्डितः अस्मि, असामान्यः, मृग्यतां मादृशोऽन्यः इति गर्जन्नेव श्लोकरूपेण अन्तः प्रविष्टवान्। वादः प्रवृत्तः, परन्तु अल्पे एव काले राजास्थानपण्डितः पराजयं प्राप्तवान्। एवं वादे जयं प्राप्तवतः तेजस्विनः शास्त्रज्ञस्य नाम यामुनाचार्यः। गच्छता कालेन यामुनाचार्यः प्रसिद्धः मीमांसा पंडितः इति ख्यातिं प्राप्तवान्। कथायाः अर्थः ज्ञातः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।